आपश्चित्तिप्यस्तर्यो पुनरा भोवनक्षणं भृतं जरिवालस्तजिन्द्र जाहि वायुर्न नियतो नो अच्छा त्वं हिधिभिर्दजासि अधिवादान ते त्वामदा इन्द्रमादयन्तु सुष्मिनं सुभिलाधरं जरित्रे एको देवत्रादयदेहिमत्तानेन्द्रमृषाणम् वज्रबाहुमसृष्टादो अभ्यर्चन्तर्कैः सदस्तुतो वीरधातुको मद्यूयम् पादस्वस्तिभिः सदा नः यो निष्टयेन्द्रमेराधितमानृभिः पुरुहूत प्रयाहि असो यशा नो विदावृते चतदो वसूनि ममदक्षसोमैः गृभीतम् देवन इन्द्रद्युमर्भास्वमः परिषिक्ता वसूनि विसृष्टतेनाभरते सुवृत्तिलियमिन्द्रम् जोहूपतिमनीषा आनो दिव आपृथिव्यादिनिदम् बर्हिः सोमवेजायाहि महन्तत्वाहरायो मध्यञ्जाङ्गूढमच्छा तव संवराय आनो विश्वाभिभूतिभिः सजोषा ब्रह्मजुषाणो हर्यस्वजाहि परीर्यच्छवीरेभिः सुप्रास्मेतद्वृषणम् सुष्पामिन्द्र येन स्तोमो महाबुदायमाहे धुरी ीवात्योनपादयन्नधायि इन्द्रत्वायमर्कयीष्ठेवसूनाम् दिवीमद्यामधीमश्रोमादन्धाः एवानायिन्द्रवार्यस्य मोर्ध्यप्रदेमहीम् सोमतिम् वे विदाम युषम् बिन्बमघवध्यः सुवीराम् यूयम् पादः स्वस्तिभिः सदा नः आलेमहनिन्द्रोत्युग्रसमन्यभो यत्समरन्तसेनाः पदादिर्यस्य बाह्वोर्मा देवनो विश्वध्या अग्निदारील निदुर्ग इन्द्रस्वधिक्यमत्राणभियेनो मर्तासो अमन्ति आरेतम् संसङ्कृणिर्निप्सोरानो भरसम्भरणम् वसूनाम् शतम् ते श्रीप्रण्णोतयः सुदासे सहस्रम् संसाबुदरातिरस्तु जनिवधर्वरुषो मर्त्यस्यास्मेद्युम्नमधिरत्नम् च देहि त्वामतो हीन्द्रक्रत्वे अस्मि त्वामतो विदुःसूररातौ निःश्वेदायुरग्निवौद्राङ्कोकृणश्व हरिवोरमध्ये उत्साहेते हर्यस्वाय सूरनिन्द्रेदो देवदूतमि जानाः सत्रागृधि सुखना सूरभृत्रा भयम् दरुद्राः सलया भवाजम् एवान इन्द्रवार्यस्य मूर्ध्य प्रदे महीम् सुमतिम् वे विदाम इदम् बिन्वमघवद्भ्यः सुवीराम् यूयम् पादस्वस्तिभिः सदा नः नो मयेन्द्रमसूतो ममोदना ब्रह्माणो मघवानम् सुदासः तस्मामुक्तम् जनयेयद्विजोषन् नृपन्नवीयः शृणवद्यथा नः मुक्तमुक्ते सोमयेन्द्रम् ममादनीथे नीथे मघवानम् सुदासः यदीन्द्रवारपितरनपुरासमानदक्षावसेहवन्दे चकारदा कृणवन्धो न मन्याजानि ब्रुवन्ति वेधसुतेषु जनीरिभवतिरेकः समानो निमानजयपुरीन्द्रस्तु सर्वाः एवारमाहुरुदशृण्भयेन्द्रयेको विभक्ता तरणिर्मघानाम् यस्तुराभूतयो यस्य पूर्वीरस्मे भद्राणि सस्तरप्रियाणि देवावृषैन्द्रभूतयेन्द्रेन् कृष्णीनाम् वृषभम् सुते गृह्णाति
सहस्रिणो मिमाजान्यूजम् पादस्वस्तिभिस्तदारः इन्द्रम् नरो नेमधीताः कार्याधियस्ताः शूरो निरादासवसश्च कान आगोमाजिभ्रे भजात्वम् नः य इन्द्रसुष्मोमघवन्ते अस्य शिक्षासकृभ्यः पुरोदनृभ्यः त्वम् निरुणामघवन्निचेता अपावृथिवरीवृतन्दराधाः इन्द्रो राजा जगदश्च ऋणीनाम शिक्षनिरूपम् यदस्ति ततोदेवसूनिरोध उपस्तुरसि सर्वाय नूचिन्नैन्द्रो मघवासभूति आनो वाजन्निजमतेन भूति अनो नायस्य लक्ष्मीनापीपाय वामन्वृभ्यो अभिवीतासहिभ्यः नो इन्द्रराजेव दैवस्त्रिधीनाते मनोऽवृत्याम मघाय गोमदस्वा भद्रता भद्यन्द्रो यूजम् पात स्वस्तिभिस्वदानः ब्रह्माण इन्द्रोपायाहि विद्वानर्वाञ्चस्ते हरायः सन्तु युक्ताः विश्वे विद्धित्वा विहवन्तमर्ता अस्माकमच्छ्रेणिः विश्वमिन्द्र हवन्त इन्द्रमहिमाव्यानद्ब्रह्मयत्वासीसवसिन्द्रीणाम् आयद्वज्रम् दधिरे हत उग्रघोरः सङ्कृत्वा ज्येष्ठाषाढः तव प्रणीतेन्द्रयोः बाणान् संयन्द्रेन्द्रोदीनिनेथ महे क्षत्राय सवासे हि जज्ञेतूतु चिन्तितूतु जिरसि स्मत् ये भिन्न इन्द्राभिरचरुणेतासोक्षिते प्रजयच्चष्टे अमृतमनेनावरद्विता वरुणो माजीनः स्यात् मोचे मेदिन्द्रम् मघवानेनम् महो राजो राधसो यद्धरन्नः यो अर्चतो ब्रह्म कृतिममिष्ठो यूयम् पात स्वस्तिभिस्तदानः अयम् गोमायिन्द्रदुभ्यम् द्वन्द्वालप्रयाहि हरिभस्तदो नाः अस्य सुषोदस्य चारोर्ददो मघानी मघवन्निजानः ब्रह्मन्निरब्रह्म कृतिञ्जुषाणोर्वाचीनो हरिभिर्याहियूयम् अस्मिन्नोषुतवानेमादयशोमब्रह्माणि शृणवजिमानाः काते अस्त्यरम् कृति सूक्तैः कदा नूनम् दे मघवन्दादेव विश्वामीरादतने त्वायाधामयेन्द्रशृणभोहवेम उतो घाते पुरुष्या आयासनेवाम् पूर्वे रामशृणो ऋषीणाम् अथान्त्वामघवन् जोहवीन्द्रादिप्रमादिक्विदेव भोजे मेदिन्द्रम् मघवानयेनम् महो राजो राधसो यद्धरन्नः यो अर्चतो ब्रह्म कृतिममिष्ठो यूयम् पात स्वस्तिभिस्तदानः आणो देवसभासायाहि तुष्णिन्भवा इन्द्रराजो अस्य महे नम्नाय नृपते दुरद्रमहि क्षरत्राय पुंसाय सूर हवन्तमुत्वाहव्यम् विवाजितोरसूराः सूर्यस्य धातौ त्वम् विश्वेजने त्वम् वृत्राणि रन्धया सुगन्तु अर्हादिन्द्रसुभिराभ्युच्छान्ततो यत्केतुमुपमम् समत्सु ज्ञा अग्निश्चेदशूरो न होताहुमानो अत्र सुभराय देवान् भजन्ते तायन्द्रजे च देवस्तवन्तशूरदतो मघानि यच्छासूरेभ्यामम् वरोधाम् स्वाभुवो जरणामश्नवन्त भोजे मेदिन्द्रम् मघवानमेनम् महो राजो राधसो यद्रदन्नः
यो अस्यातो ब्रह्मा गतिमविष्ठो यूजम् पात स्वस्तिभिः सदा नः प्रभ इन्द्राजमादनम् हर्यस्व जगाजत सखाजस्व भाव्ने संसे दुःखम् सुदान बभुतज्जक्षम् यथानराः चतुर्मासते स्पन्नायिन्द्रवाजयुस्तम् गव्युः सदक्रतो त्वम् हिरण्युर्वसो वजमिन्द्रत्वाज बोभिप्रणोरुमोर्हन् विद्धित्वा अस्य नो वसो मानो निरेजवक्तवेजोरम् धीरनाम्ने ते अभिक्रतुर्मम त्वम् मर्मासि सप्रसः पुरो योधश्च वृत्रहन् त्वया प्रतिब्रुवे युजा महाउदासियस्य ते दुःस्रधावरीसहाः अम्नाते इन्द्रोदसी तन्त्वा मरुत्वा जीवनिभुवद्वानी सजावरी रक्षमाणा सहद्युभिः ऊर्ध्वादस्त्वान्निन्द्रबोधुपन्धस्त्वमुपद्यवि सन्तेनमन्द्रकृष्टयाः प्रभो महेमाधिवृधे भरध्वम् मृदेदसे प्रसुमतिङ्ग्रेणध्वम् इषः पूर्वेः प्रजराजर्षणि प्राः गुरुव्यजासे महिनेषु वृत्तिमिन्द्राय ब्रह्म जनयन्तभिप्राः तस्य व्रताणि नमेनन्ति धीराः केन्द्राम्बाणीरनुत्तमन्यमेव सत्राराजानन्दशिरे सहध्यै हर्यस्वाजबर्हजा समामीर मूढतुताभागतश्चारे आत्मन्नीरवमन् आराताचित्सरमादम् नारायीहवासन्नुपश्रुति इमे हे ब्रह्मसुभेदामसते इन्द्रे कामम् जरिगारो वसूयघोरसेन पादमादधुः राजस्कामो वज्रहस्तम् सुदक्षीणम् भुवे इम इन्द्राय संविदे सोमासो दध्यासिरः ताम् आमदाय वीरहस्तपीतये हरिभ्याम् या श्योका श्रवच्छन्नयीयदेवसूनाम् नूचिन्नो मध्यगिरः सत्यश्चेत्यः सहस्राणि सदादरन्नगर्दित्सन्तमामीनत् स वीरो अप्रवेक्षुरेन्द्रेण शुशुभे नृभिः यस्ते सुनोत्या च धावति भवावरूधमघवन्मभोनाङ्गत्समजासिद्धः विद्वाहदस्य वेदनम् भयेनाशोभरागयम् सुनोता सोमवाप्ने सोमहीन्द्राय वज्रिणे पचतापत्तीरवसे गणध्वरि तृणन्य तृणते मयाः मा स्नेधर स्वामिनो रक्षतामहेर्गणध्वम् राज आदुजे तरणिनिज्याय दीक्षेति पुष्यधिरदेवासः कपत्रवेः न किः सुदासोरथाम्बर्याः सनरीरवत् इन्द्रायस्याभितायस्य मरुगोमत्सगोमादिभ्रजे गमद्वाजम् वाजयन्नेन्द्रमर्त्योजस्य त्वमाभिता भुवाः अस्माकम् बोध्यवितारसानामस्माकम् सूरणाम् उदिन्वस्य चयम् शोधनन्न जिज्ञुडाः यजेन्द्रो हरिवान्नदभन्दिलाम् विभोदक्षणम् दधाति सोमिनि मन्त्रमखर्वम् सुधीतम् सुपेशसम् दधात यज्ञेष्वा पूर्वीश्चन प्रसीतयस्तरन्ति तञ्ज इन्द्रे कर्मणाभुवत् कस्तमिन्द्रत्वा वा सुमानत्यो दधर्षति श्रद्धायित्ते मघवन्वार्ये जीवाजीवाजम् सिदासति मघो न स्मरत्रहत्येषु चोदयजे ददाति प्रियावसु
तव प्रणीति हर्यस्वसूरिभिर्विश्वातरे मधुरिका तवेदिन्द्रावमम्बसत्वम् पुष्यसि मध्यमम् सरत्रा विश्वस्य परमस्य राजसि न कृष्ट्वा घोषो बृण्वते त्वम् विश्वस्य सनदादिश्रुतोयीम् भवन् जाजजाः तवायम् विश्वः पुरुहूतपार्थिवो वस्युर्नाम भिक्षते यदिन्द्रयावतस्त्वमेतावदहमीशीय स्तोतारमिद्दीशिके यरदापसोरमावत्त्वाय राशीय शिक्षेयमिन्नाहयदेवे राज आकुहचिद्विदे नये त्वदन्यम् मघवन्नाप्यम्बस्यो अस्ति पिताचर करणलित्सीशासदिवाजम् पुरम् ध्यायुजा आभजिन्द्रम् पुरुहूतम् न मे किला नेमिम् दष्टेव सुध्रुवम् न दुष्टुतीमनत्यो वेन्द्रदेव स्वनश्रेधन्तम् रयम् न सत् सुसत्यमिन्नघवन्तोऽभ्यम् मावदे देष्णम् यत्पार्ये दिवि अभित्वा सूरनो नमो दुग्धायिव धेनवाः ईशानमस्य जगदस्वद्विषमीशानमिन्द्रतस्थुभाः न त्वा वाङ्कन्यो दिव्यो न पार्थिवो न जातो न जरिष्यते अश्वायन्तो हवनिन्द्रवायिनो गव्यन्तस्त्वाहवामहे अभिषदस्तदा भरेन्द्रजानकलीयः पुरोवसुर्हिमघवन् सनादिपरे भरेदहव्याः परामघवन्नमित्रान् सुरेवानो वसूकृति अस्माकम् बोध्यपितामाः धने भवा वृधःसखीनाम् इन्द्रकृतम् नाभारपिता पुत्रेभ्यो यथा शिक्षा नो अस्मिन् पूर्वहूतयामानि जीवाज्योतिरसीमहि मा नो अज्ञाता वृजना दुराज्यो ओमाधिवास अवक्रमः त्वया भयम् प्रवदस्वस्वदीरपोतीशूरतरावसि स्वित्यम् च मा दक्षिणदस्तबद्धाधियम् जिन्वासो अभिः प्रमन्दुः उत्तिष्ठन् वोचे परिबर्हिषो नृमे दूरादवीरवे वसिष्ठाः दूरादिन्द्रमनजन्नासुतेन त्रिगो वै शान्तमधिपान्तमुग्रम् आसद्युम्नस्य वा यदस्य सोमात् सुधादिन्द्रो वृणीता वसिष्ठान् येवेन्नुकम् सिन्धुमेभिस्तदा देवेन्नुकम् भेदमेभिर्जघान येवेन्नुकम् दासराज्ञे सुदा सम्रावदिन्द्रो ब्रह्मणावो वसिष्ठाः जुष्टीनरो ब्रह्मणावः पितॄणामक्षमव्ययन्न किलारिष यच्छक्वारेषु गृहारवेन्द्रेशमदधाता वसिष्ठाः उद्याविवे कृष्णजो नाथिदासोदीधयुर्दासराज्ञे वृदासाः वसिष्ठस्यस्तु भर इन्द्रो अश्रो दुरुन्द्रुत्सुभ्यो अकृणोदु लोकम् दण्डा जिवेद्गो अजानास आसन् परिच्छिन्नाभगासाः अभर च उपजेता वसिष्ठादितृत्सूनाम् विशो अप्रथन्त त्रयः कृण्वन्ति भुवनेषु रेतस्तिस्रः प्रजा आर्या ज्योतिरद्राः त्रयो धर्मासम् सदन्ते सर्वानो विधुर्वसिष्ठाः सूर्यस्येव वक्षसो ज्योतिरेणाम् समुद्रस्येव महिमागभीरः पादस्येव प्रदभवान्येन स्तोमो वसिष्ठा अन्वेदमेव तैन्यम् हृदयस्य प्रकेतैः सहस्रावल्समभिसञ्चरन्ति यमेन ततम् पादिधिम् वयम् सोत्सरसौपासे दुर्वसिष्ठाः
विद्युतोज्योतिपरी सन्धिहारम् मित्रावरुणायतपश्यतान्त्वा तत्तेजन्मोदैकम् वसिष्ठारश्चोयत्वा विष आजभार उदासीनैत्रावरुणो वासिष्ठोर्वस्या ब्रह्मन्मनसोऽधीजातः रत्सम् स्कन्दम् ब्रह्मणा देव्येन विश्वे देवाः पुष्करे त्वा ददन्त स प्रजेत उभयश्च प्रविद्वान् सरसदानभुतभासदानः यमेन ददम् परिसिम्ब यष्यन्नत्सरसः परिजज्ञे वसिष्ठः सदेह जाताभिषितानोभिः कुम्भेरे तस्य क्रियतु समानम् ततो रमाण उदीयाजमध्यात्ततो जातम् श्रीमाहुर्वसिष्ठम् उक्तभृतम् सामृतम् विभर्त्यग्रवाणमिभ्रप्रभदात्यग्रे उपैयमाध्वम् सुमनस्य मानावो गच्छाति प्रतृतो वसिष्ठः प्रसुक्रैतु देवी मनीषा अस्मत्सुरक्तो रसो न बाजी विदुः पृथिव्याधिवो जनित्रम् शृण्वन्द्यापो अधक्षरन्तीः आपस्थितस्मै बृण्वन्द पृथ्वीर्वृत्रेषु रामम् सनन्द भूराः आधोर्ष्वस्मै दधाता स्वानेन्द्रो न भद्रीरण्यबाहुः अभिप्रस्थाता हे वयज्ञम् जाते भवत्मान्मनाहिनोद मना समत्सो हिनोत यज्ञम् दधात केतुम् जनाय भीरम् उदस्य सुष्माद्धानुर्नार्तविभक्ति भारम् पृथिवीन भूम वयामि देवान् अजादुरग्ने साधन् धृतेन धियम् दधामि अभिवो देवीम् धियम् दधिध्वम् प्रवो देवत्रावाचम् कृणुध्वम् आचष्टासाम् पाथो नदीनाम् वरुण उग्रः सहस्रदक्षाः राजा राष्ट्राणाम् पेशो नदीनाम् नुतमस्मै क्षरत्रम् विश्वायु अभिष्टो अस्मान् विश्वासु भिक्षज्यम् क्रोधनम् निःसोः वेदधिज्यद्धिषामसे वायुजो नवेष्वग्रभस्तनूनाम् अभीन्नो अग्निरव्यान्नमोभिः प्रेष्ठो अस्माधायि स्तोमः सजोर्देवेभिरवान्नपातम् सखाजम् रध्वम् शिवो नो अस्तु अब्जामुक्थैरहिम् गृणेषे बुद्धेन लीनाम् रजस्तु शीलन् मानो यद्बुद्ध्यो ऋषेधान्मा यज्ञो अस्य श्रीसृतायोः उदल येषु ऋषस्वबोध प्रदायेयम् शर्धन्तो अर्यः तपन्ति सत्रम् स्वा अन्नभूमा महासेनासो अमेरिवाम् आयन्नः पत्नीर्गमञ्चच्छात्पष्टा सुपानिर्दधातु वीरान् प्रदीनस्तो मन्त्रष्टा दुषेदस्यादस्ते अरमदिर्वसूयुः तानो राजन्राजिषाचो वसून्यारोदसी वरुणानि शृणोतु वरूत्रीभिस्तु सरणो नो अस्त्वष्टा सुतत्रो विदधातु राजाः तन्नो राजः पर्वतास्तन्नापस्तद्राजिषाचोषधीरुतद्योः वनस्पतिभिः पृथिवी सजोषा उभेरोदसी परिपासतो नः अनुत दुर्वीरोदसी जिगातामलुध्यक्षो मरु न इन्द्र सखा अनु विश्वे मरुतो ये सहासो राजस्यामधरुणम् धियध्यै तन्न इन्द्रो मरु नो मित्र अग्निना पपोषधीर्बलिरोषन्त सर्वम् श्याममरुतामुपस्थे यूयम् पाद स्वस्तिभिः सदानः छन्न इन्द्राग्निभवतामवोभिश्च न इन्द्रावरुणागातहव्या
सविन्द्रा सोमा सुभिदायन्नरिन्द्रा भूषणाभाजसातौ सन्नो भगस्तमो नस्तम् सो अस्तु सन्नः पुरम् धिस्तमो सन्तु राजाः सन्नः सत्यस्य सुयमस्य संसन्नो अन्यमापूर्वजातो अस्तु सन्नो जाता समो धत्ता नो अस्तु सन्न गुरुचि भवतु सुधाभिः संरोदीर्घीषन्नो अद्रिशन्नो देवानाम् सुभवानि सन्तु शरन्नो आग्निर्ज्योतिरनीको अस्तु सन्नो मित्रावरुणा वस्विनासम् सन्नः सुकृताम् सुकृतानि सन्तु सन्नाजिभिव अधिवाधुवाताः सन्नाद्यावा पृथिवी पूर्वभूतौ समन्तरिक्षम् ऋषयेनो अस्तु सन्नकोषधीर्वरिणो भवन्तु सन्नो रजसस्पतिरस्तु जिष्णो सन्नजिन्द्रो वसुभिर्देवो अस्तु समादित्येभिर्वरुणस्तु संसाः सन्नो रुद्रो रुद्रेभिर्जलाः सन्नस्त्वष्टाग्नाभिरिघशृणोतु सन्नः सोमो भवतु ब्रह्म सन्नः सन्नो ग्रावाणः समु सन्तु यज्ञाः सन्नः स्वरूणाम् हितयो भवन्तु सन्नः प्रस्वासंवस्तु वेदिः सन्नः सूर्य गुरुचक्षाहुदेतु सन्नः ततस्र प्रदिशो भवन्तु सन्नः पर्वता ध्रुवयो भवन्तु सन्नः सिन्धावः समूथन्त्वापाः सन्नो अरीतिर्भवतु व्रतेभिः सन्नो भवन्तु मरुतः स्वर्गाः सन्नो विष्णुसमो पुराणो अस्तु सन्नो भवेद्रम् धर्मस्तु वायुः सन्नो देवस्य विजात्रायमानः सन्नो भवन्तुषसो विभाति सन्नः पर्जन्यो भवतु प्रजाभ्यः सन्नः क्षेत्रस्य पतिरस्तु शम्भुः सन्नो देवा विश्वदेवा भवन्तु सं सरस्वती सहधीभिरस्तु समाभिराजस्वमूरादिराजः सन्नो दिव्याः पार्थिवाः सन्न अप्याः सन्नः सत्यस्य पदयो भवन्तु सन्नो अर्वन्तः समो सन्तु गावाः सन्नर्भवः सुहृतः सुहस्ताः सन्नो भवन्तु ऋतरो हवेषु सन्नो अजजेत पाद्देवो अस्तु सन्नो ह्यर्बुद्ध्यासमुद्रः सन्नो अपान्नपात्तेरुनस्तु सन्नः प्रश्निर्भवतु देवगोपा आदित्या रुद्रावसवोजुषन्देदम् ब्रह्म क्रियमानन्दवीयः शृण्वन्तु नो दिव्याः पार्थिवासो गोजाता उदये यज्ञियासः ये देवानाम् यज्ञियानाम् मनोर्यजत्रा अमृतार्दज्ञाः ये नो नासन्तामुर्गायमद्ययूयम् पादस्वस्तिभिः सदा नः संवदीः पारयन्त्येते तम् पृच्छन्ति वचो युजा अभ्यारन्तम् जमाकेतुम् यजेवेदमिति ब्रवन् भासाकेतुम् परिश्रुतम् भारतीर्ब्रह्मवर्धनीः सञ्जानामयी माता यजेवेदमिति ब्रवत् इन्द्रस्तम् किम् विभुम् प्रभुम् भानुनेयम् सरस्वती येन सूर्यमरोच यद्येने रोदसी उभे युषस्वाग्ने अङ्गिरः कान्वम् मेध्यादिशिम् मात्वा सोमस्य वर्वेहत्सुतस्य मधुमत्तमः त्वमग्ने अङ्गिरश्रोचस्वदेववीतमः आसन्तमसन्तमाभिरभिष्टेभिः शान्तिः स्वस्तिम कुर्वत सन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु सन्नोद्यावा पृथिवी सम्मृदाभ्यः सन्नाजेधिद्विपदे सञ्चतुष्पदे
भद्रं नो अपि वादयमानाः ॐ हरिः ॐ प्रब्रह्मैः दुसदाना धृतस्य विरस्मिभिः सन्दृशय सूर्योगाः विशालो नार्षिभिस्रभुर्वी पृथुप्रतीकमध्ये अग्निः इमां वां मित्रावरुणासु भृत्यमिघनन्नकृण्वे असुरानवीयः इनो वा मन्यप्पाजमीरदब्धोजनञ्च मित्रो यदधिब्रुवाणः आवादस्य ध्वजदोरन्तगित्यापी भयन्त धेनभोनसूदाः महो दिवस्सदा नेदाय मानो चक्रतदृढवस्तस्मिन्नूढन् गिराजयेताजिरजद्धरी गयिन्द्रप्रिया सुरथासूरधारु प्रजो मन्यम् ऋक्षतो भिनात्या सुक्रतो वर्जमनम् न वृत्याम् यजन्ते अस्य भक्ष्यम् वयश्चरमस्विनस्वर्गस्वधामन् विवृक्षो बाबधेर्भिस्तवारो रुद्राज प्रेष्ठम् आयत्सारम् यशसो वापसानाः सरस्वती सप्तधी सिन्धूपाता याः सुष्वयन्द्रसुदुघाः सुधारा अभिस्वे नपयसापीप्यानाः उदत्येनो मरुतो मन्दसानाधियम् तोकम् च वाजिनो वन्तु मानः परिख्यदक्षराचरन्त्यवीवृधन्यजन्ते रयिम्नाः प्रभो महीमरमातिम् कृणध्वम् प्रभूषणम् विदध्यानीलम् भगनम् धियो विकारम् अस्याः सातौ वाजम् राधिकाचम् पुनम् धिम् अच्छायम् वो मरुतः श्लोक ये त्वच्छा विष्णुम् निषिक्तपामबोधि उद प्रजायै गृह्णते वयो धुर्यूयम् पादस्वस्तिभिस्तदानः आपो वायुष्टो भगतस्तवध्येरसो वाजारुक्षणामृक्तः अभित्रिवृष्टैः स्वबाले ऋतो मेर्मदे सुधिप्रामभिणध्वम् यूयम् हरत्नम् भगवत्सु धत्तः स्वदृशारुभृक्षणो अमृक्तम् संयज्ञेरस्वधावन्तः पिबध्वम् विनो राधांसि मतिभिर्दयध्वम् उपोचितैमघेष्टम् महो अर्भस्य वसूनो विभागे महाते पूर्णा वसूनागभक्तेन सूनृता निजामदेव सव्याः त्वमिन्दस्त्वजासानुभुक्षा वाजो न साधुरस्तमे श्रुत्वा वयम् नुते दास्वाम् सस्यामब्रह्म गृह्णन्तो हरिभो वसिष्ठाः सनीतादिप्रवतो दादुते चिद्याभिर्विवेणो हर्यस्वधीभिः भवन्मानुते युज्याभिरुचीरन इन्द्रराज आदर्शस्येः मारयादेव वेधनस्पन्दः कदा न इन्द्रवचासो बुबोध अस्त्रम् प्रात्याधियादयम् सुवीरम् वृक्षाणो अर्भाण्योहीतभाजी अभियम् देवी निर्वीतिश्चिति सेनक्षम् तयिन्द्रम् शरदः सुवृक्षाः पुरत्रिबन्धर्जरदष्टिमेत्यस्व वे संयम् कृणवन्तमृताः आ नो राधाम् शरीरस्तवध्या आरायोऽयम् सुपर्वादस्य रातौ सदा नो दिव्यः पायुश्रीभक्तु यूयम् पादः स्वस्तिभिः सदा नः उदर्श देवः स पिताय यामहिरण्ययी मम किम् यामसि श्रेत् नूनम् भगो हव्यो मानुषेभिर्वियो रत्ना पुरूपसुर्दधाति उदुदिष्टसदिलश्रद्ध्या अस्य हिरण्यपाणे प्रभेदावृतस्य यो उर्वीम् पृथ्वी भवतिम् सृजान आनृभ्यो मत्तभोजनम् सुमानः
अभिष्ठुतस्य पिता देवो अस्तु यमा जिद्युस्येव सुरभो गृह्णन्ति सनत्सो मान्नमस्या अस्तनो धाद्विश्वे विपायुपायुभ्यन्ति सूरीः अभियं देव्यदिर्घ्नादि सबन्देवस्य सवितर्जुषाणा अभिसम्राजो वरुणो गृह्णन्त्यभिमित्रासो अर्यमासजोषाः अभिये मिथो भनुषः सपन्ते रात्रिम् दिवो रात्रिरतः पृथिव्याः आयुर्बुद्ध्या उदरः शृणोदवरोत्येकधेनुभिर्निपातु अनदन्नो जास्त्वधर्मम् श्रेष्ठरत्नम् देवस्य स विदुरीयानः भगमुग्रोपसेजोगवीति भगमनुग्रो अधयातिरत्नम् सन्नो भवन्तु वाजिनो हवेषु देवतादाभिदत्रवस्वर्काः जम्भयन्तो हि मृगम् रक्षाम् सिदनेभ्यस्तद्यूजभन्नमीवाः वाजे वाजेवतवाजिनो नो धनेषु विप्रावृताः अस्य मध्वः पिबतमादयध्वम् तृप्ताया तपसि भद्रे भजानैः ो अद्विस्सु मनिम्बस्वो अस्येत्प्रतीतिदेवतादिमेति भेजाते अद्रीरथ्ये भवन्तामृतम् होता नैषितो यजाति रमाविजेतु प्रजाभिर्हिरेधामा विश्वदीवभीरीटय्याते विशामग्नो ऋणतः पूर्वभूतौ वायुः पूषा स्वस्तये युत्वान् ज्वजा अत्रवसवोरन्धदेवा पुरामन्तरिक्षे वर्जयन्त शुभ्राः अर्वाक्पथमूरुज्रयः कृणध्वाम् श्रोता दूतस्य यज्ञो नो अस्य ते हि यज्ञेषु यज्ञिया सभूमाः सधस्तम् विश्वे अभिसन्ति देवाः ताम् अध्वरौ सर्वरक्षयते सृष्टिभगम् नासत्यापृन्धिम् आग्नेयो दिव आपृथिव्या मित्रम् बाहवरो नवीन्द्रामग्निम् आर्यमनमदीतिम् विष्णु मेधाम् सरस्वती मनो मादयन्ताम् हरेहग्नम् मधुरज्ञानाम् नक्षत्रमुम्मत्यानामसिन्वन् धारादिमादिदस्यम् सदासाम् सक्षीमयुज्येभिर्नुदेवैः नूरोदासी अभिष्टु देवसिष्ठैर्दावा नो वरु नो मित्र अग्निः यच्छन्तु चन्द्रा उपमन्नो अर्कम् यूयम् पादस्वस्तिभिः सदा नः को सृष्टिर्विदत्सा आसमे सोमम् दधीमहि तुराणाम् यदद्य देवस्य पिता सुपादि श्यामास्य रत्निनो विभागे मित्रस्तन्नावरो नो रोदसी दत्युभक्तमिन्द्रो अर्यमादधातु दिनेष्टु देव्यति दीर्घो वायुश्चयनि युवैते भगश्च सेदुग्र अस्तु मरुदस्व सुष्ठीयम् मर्गम् मृगदस्वावाच उदे मग्निः सरस्वती जुनन्तिलस्य रायः पर्येतास्ति अयम् हि एतावरु न ऋतस्य मित्रो राजानो अर्यमा बोधुः सुगमा देव्यजी किरणपाते नो अम्भो अधिवर्षन्नरिष्टाय अस्य देवस्य वीरुषो भजा विष्णो रेणस्य प्रभृते हविर्भिः वीरैः रुद्रो रुद्रियम् महित्वम् याधिष्टम् वर्तिरश्विना विरावत् मात्रपूरणन्नाघृणयरस्योऽवरोत्रीयद्राशादस्तरासन् मयो भुवो नो अर्वन्तो निपान्तु वृष्ट्यम् वरिज्वापातो ददातु नूरोदसी अभिष्टु देवसिष्ठैर्वृतावा नो वरु नो मित्र अग्निः यच्छन्तु चन्द्रापूपमन्नो अर्कम् यूयम् पादस्वस्तिभिः सदा नः ॐ